श्लोक 1। वामे यस्य स्थिता राधा श्रीश्च यस्यास्ति वक्षसि। वामे यस्य स्थिता राधा श्रीश्च यस्यास्ति वक्षसि। वृंदावन विहारं तं श्रीकृष्णं हृदि चिन्तये। वृंदावन विहारं तं श्रीकृष्णं हृदि चिन्तये। श्लोक 2। लिखामि सहजानंद स्वामी सर्वान् निजाश्रितान्। लिखामि सहजानंद स्वामी सर्वान् निजाश्रितान्। नानादेशस्थितान् शिक्षा पत्रीं वृत्तालय स्थितः। नानादेशस्थितान् शिक्षा पत्रीं वृत्तालय स्थितः। श्लोक 3। भ्रात्रो राम प्रतापेच्छा रामयोर्धर्म जन्मनोः। भ्रात्रो राम प्रतापेच्छा रामयोर्धर्म जन्मनोः। यावयोध्या प्रसादाख्य रघुवीराभिधौ सुतौ। यावयोध्या प्रसादाख्य रघुवीराभिधौ सुतौ। श्लोक 4। मुकुंदानंद मुख्याश्च नैष्ठिका ब्रह्मचारिण। मुकुंदानंद मुख्याश्च नैष्ठिका ब्रह्मचारिण। गृहस्थाश्च मया राम भट्टाध्याये मदाश्रयाः। गृहस्थाश्च मया राम भट्टाध्याये मदाश्रयाः। श्लोक 5। सधवा विधवा योषा याश्च मच्छिष्यतां गताः। सधवा विधवा योषा याश्च मच्छिष्यतां गताः। मुक्तानन्दादयो ये स्युः साधवश्चाखिला अपि। मुक्तानन्दादयो ये स्युः साधवश्चाखिला अपि। श्लोक 6। स्वधर्मरक्षिका मे तैः सर्वैर्वाच्या सदाशिषः। स्वधर्मरक्षिका मे तैः सर्वैर्वाच्या सदाशिषः। श्रीमन्नारायणस्मृत्या सहिता शास्त्रसम्मताः। श्रीमन्नारायणस्मृत्या सहिता शास्त्रसम्मताः। श्लोक 7। एकाग्रेणैव मनसा पत्रिलेख सहेतुक। एकाग्रेणैव मनसा पत्रिलेख सहेतुक। अवधार्योऽयमखिलैः सर्वजीवहितावहः। अवधार्योऽयमखिलैः सर्वजीवहितावहः। श्लोक 8। ये पालयन्ति मनुजाः सच्छास्त्र प्रतिपादितान्। ये पालयन्ति मनुजाः सच्छास्त्र प्रतिपादितान्। सदाचारान् सदा तेत्र परत्र च महासुखाः। सदाचारान् सदा तेत्र परत्र च महासुखाः। श्लोक 9। तानुलङ्घ्यात्र वर्तन्ते ये तु स्वैरं कुबुद्धयः। तानुलङ्घ्यात्र वर्तन्ते ये तु स्वैरं कुबुद्धयः। त इहामुत्र च महत् लभन्ते कष्टमेव हि। त इहामुत्र च महत् लभन्ते कष्टमेव हि। श्लोक 10। अतो भवद्भिर्मच्छिष्यैः सावधानतयाखिलैः। अतो भवद्भिर्मच्छिष्यैः सावधानतयाखिलैः। प्रीत्यैतामनुसृत्यैव वर्तितव्यं निरन्तरम्। प्रीत्यैतामनुसृत्यैव वर्तितव्यं निरन्तरम्। श्लोक 11। कस्यापि प्राणिनो हिंसा नैव कार्यात्र मामकैः। कस्यापि प्राणिनो हिंसा नैव कार्यात्र मामकैः। सूक्ष्मयूका मत्कुणादेरपि बुद्ध्या कदाचन। सूक्ष्मयूका मत्कुणादेरपि बुद्ध्या कदाचन। श्लोक 12। देवता पितृयागार्थमप्यजादेश्च हिंसनम्। देवता पितृयागार्थमप्यजादेश्च हिंसनम्। न कर्तव्यमहिंसैव धर्म प्रोक्तोऽस्ति यन्महान्। न कर्तव्यमहिंसैव धर्म प्रोक्तोऽस्ति यन्महान्। श्लोक 13। स्त्रिया धनस्य वा प्राप्ते साम्राज्यस्यापि वा क्वचित्। स्त्रिया धनस्य वा प्राप्ते साम्राज्यस्यापि वा क्वचित्। मनुष्यस्य तु कस्यापि हिंसा कार्या न सर्वथा। मनुष्यस्य तु कस्यापि हिंसा कार्या न सर्वथा। श्लोक 14। आत्मघातस्तु तीर्थेऽपि न कर्तव्यश्च न क्रुधा। आत्मघातस्तु तीर्थेऽपि न कर्तव्यश्च न क्रुधा। अयोग्याचरणात् क्वापि न विशोद्बन्धनादिना। अयोग्याचरणात् क्वापि न विशोद्बन्धनादिना। श्लोक 15। न भक्षं सर्वथा मांसं यज्ञशिष्टमपि क्वचित्। न भक्षं सर्वथा मांसं यज्ञशिष्टमपि क्वचित्। न पेयं च सुरामद्यमपि देव निवेदितम्।
न पेयं च सुरामद्यमपि देवनिवेदितम्। श्लोक 16। अकार्याचरणे क्वापि जाते स्वस्य परस्य वा अकार्याचरणे क्वापि जाते स्वस्य परस्य वा अंगच्छेदो न कर्तव्य शस्त्राद्यैश्च क्रुधापि वा अंगच्छेदो न कर्तव्य शस्त्राद्यैश्च क्रुधापि वा। श्लोक 17। स्तेन कर्म न कर्तव्यं धर्मार्थमपि केनचित् स्तेन कर्म न कर्तव्यं धर्मार्थमपि केनचित् सस्वामि काष्ठपुष्पादि न ग्राह्यं तदनाज्ञया सस्वामि काष्ठपुष्पादि न ग्राह्यं तदनाज्ञया। श्लोक 18। व्यभिचारो न कर्तव्यः पुंभिः स्त्रीभिश्च मां श्रितैः व्यभिचारो न कर्तव्यः पुंभिः स्त्रीभिश्च मां श्रितैः द्युतादिव्यसनं त्याज्यं नात्यं भंगादिमादकम् द्युतादिव्यसनं त्याज्यं नात्यं भंगादिमादकम्। श्लोक 19। अग्राह्यान्नेन पक्वं यत् अन्नं तदुदकं च न अग्राह्यान्नेन पक्वं यत् अन्नं तदुदकं च न जगन्नाथपुरं हित्वा ग्राह्यं कृष्णप्रसाद्यपि जगन्नाथपुरं हित्वा ग्राह्यं कृष्णप्रसाद्यपि। श्लोक 20। मिथ्यापवादः कस्मिंश्चित् अपि स्वार्थस्य सिद्धये मिथ्यापवादः कस्मिंश्चित् अपि स्वार्थस्य सिद्धये नारोप्यो नापशब्दाश्च भाषणीयाः कदाचन नारोप्यो नापशब्दाश्च भाषणीयाः कदाचन। श्लोक 21। देवतातीर्थविप्राणां साध्वीनां च सतामपि देवतातीर्थविप्राणां साध्वीनां च सतामपि वेदानां च न कर्तव्या निन्दाश्रव्या न च क्वचित् वेदानां च न कर्तव्या निन्दाश्रव्या न च क्वचित्। श्लोक 22। देवतायै भवेद्यस्ये सुरामांसनिवेदनम् देवतायै भवेद्यस्ये सुरामांसनिवेदनम् यत्पुरोजादिहिंसा च न भक्षं तन्निवेदितम् यत्पुरोजादिहिंसा च न भक्षं तन्निवेदितम्। श्लोक 23। दृष्ट्वा शिवालयादीनि देवागाराणि वर्त्मनि दृष्ट्वा शिवालयादीनि देवागाराणि वर्त्मनि प्रणम्यतानि तद्देव दर्शनं कार्यमादरात् प्रणम्यतानि तद्देव दर्शनं कार्यमादरात्। श्लोक 24। स्ववर्णाश्रमधर्मो यः स हातव्यो न केनचित् स्ववर्णाश्रमधर्मो यः स हातव्यो न केनचित् परधर्मो न चाचर्यो न च पाखण्डकल्पितः परधर्मो न चाचर्यो न च पाखण्डकल्पितः। श्लोक 25। कृष्णभक्ते स्वधर्माद्वा पतनं यस्य वाक्यतः कृष्णभक्ते स्वधर्माद्वा पतनं यस्य वाक्यतः स्यात् तन्मुखान्न वैश्रव्या कथा वार्ताश्च वा प्रभोः स्यात् तन्मुखान्न वैश्रव्या कथा वार्ताश्च वा प्रभोः। श्लोक 26। स्वपरद्रोहजननं सत्यं भाष्यं न कर्हिचित् स्वपरद्रोहजननं सत्यं भाष्यं न कर्हिचित् कृतघ्नसङ्गस्त्यक्तव्यो लुञ्चाग्राह्या न कस्यचित् कृतघ्नसङ्गस्त्यक्तव्यो लुञ्चाग्राह्या न कस्यचित्। श्लोक 27। चौरपापी व्यसनीनां संगपाखण्डिनां तथा चौरपापी व्यसनीनां संगपाखण्डिनां तथा कामिनां च न कर्तव्यो जनवञ्चन कर्मणाम् कामिनां च न कर्तव्यो जनवञ्चन कर्मणाम्। श्लोक 28। भक्तिं वा ज्ञानमालम्ब्य स्त्रीद्रव्यरसलोलुभाः भक्तिं वा ज्ञानमालम्ब्य स्त्रीद्रव्यरसलोलुभाः पापे प्रवर्तमाना स्युः कार्यस्तेषां न सङ्गमः पापे प्रवर्तमाना स्युः कार्यस्तेषां न सङ्गमः। श्लोक 29। कृष्ण कृष्णावताराणां खण्डनं यत्र युक्तिभिः कृष्ण कृष्णावताराणां खण्डनं यत्र युक्तिभिः कृतं स्यात् तानि शास्त्राणि न मान्यानि कदाचन
कृतं स्यात् तानि शास्त्राणि न मान्यानि कदाचन। श्लोक 30। अगालितं न पातव्यं पानीयं च पयस्तथा। अगालितं न पातव्यं पानीयं च पयस्तथा। स्नानादिनैव कर्तव्यं सूक्ष्मजन्तुमयाम्भसा। स्नानादिनैव कर्तव्यं सूक्ष्मजन्तुमयाम्भसा। श्लोक 31। यदौषधं च सूर्या सम्पृक्तं पललेन वा। यदौषधं च सूर्या सम्पृक्तं पललेन वा। अज्ञातवृत्तवैद्येन दत्तं चाद्यं न तत्क्वचित्। अज्ञातवृत्तवैद्येन दत्तं चाद्यं न तत्क्वचित्। श्लोक 32। स्थानेषु लोकशास्त्राभ्यां निषिद्धेषु कदाचन। स्थानेषु लोकशास्त्राभ्यां निषिद्धेषु कदाचन। मलमूत्रोत्सर्जनं च न कार्यं स्ठीवनं तथा। मलमूत्रोत्सर्जनं च न कार्यं स्ठीवनं तथा। श्लोक 33। अद्वारेण न निर्गम्यं प्रवेष्टव्यं न तेन च। अद्वारेण न निर्गम्यं प्रवेष्टव्यं न तेन च। स्थाने सस्वामिके वास कार्यो पृष्ट्वा न तत्पतिम्। स्थाने सस्वामिके वास कार्यो पृष्ट्वा न तत्पतिम्। श्लोक 34। ज्ञानवार्ता श्रुतिर्नार्या मुखात् कार्या न पुरुषैः। ज्ञानवार्ता श्रुतिर्नार्या मुखात् कार्या न पुरुषैः। न विवादः स्त्रिया कार्यो न राज्ञा न च तज्जनैः। न विवादः स्त्रिया कार्यो न राज्ञा न च तज्जनैः। श्लोक 35। अपमानो न कर्तव्यो गुरूणां च वरीयसाम्। अपमानो न कर्तव्यो गुरूणां च वरीयसां। लोके प्रतिष्ठितानां च विदुषां शस्त्रधारिणां। लोके प्रतिष्ठितानां च विदुषां शस्त्रधारिणां। श्लोक 36। कार्यं न सहसा किंचित् कार्यो धर्मस्तु सत्वरम्। कार्यं न सहसा किंचित् कार्यो धर्मस्तु सत्वरम्। पाठनीयाधीतविद्या कार्यसङ्गोन्वहं सताम्। पाठनीयाधीतविद्या कार्यसङ्गोन्वहं सताम्। श्लोक 37। गुरुदेव नृपेक्षार्थं न गम्यं रिक्तपाणिभिः। गुरुदेव नृपेक्षार्थं न गम्यं रिक्तपाणिभिः। विश्वासघातो नो कार्य स्वश्लाघा स्वमुखेन च। विश्वासघातो नो कार्य स्वश्लाघा स्वमुखेन च। श्लोक 38। यस्मिन् परिहितेऽपि स्युर्दृश्यान्यङ्गानि चात्मनः। यस्मिन् परिहितेऽपि स्युर्दृश्यान्यङ्गानि चात्मनः। तद्दुष्यं वसनं नैव परिधार्यं मदाश्रितैः। तद्दुष्यं वसनं नैव परिधार्यं मदाश्रितैः। श्लोक 39। धर्मेण रहिता कृष्ण भक्ति कार्या न सर्वथा। धर्मेण रहिता कृष्ण भक्ति कार्या न सर्वथा। अग्ननिंदा भयान्नैव त्याज्यं श्रीकृष्ण सेवनम्। अग्ननिंदा भयान्नैव त्याज्यं श्रीकृष्ण सेवनम्। श्लोक 40। उत्सवाहेषु नित्यं च कृष्णमन्दिरमागतैः। उत्सवाहेषु नित्यं च कृष्णमन्दिरमागतैः। पुंभिः स्पृश्या नवनीतास्तत्र ताभिश्च पुरुषाः। पुंभिः स्पृश्या नवनीतास्तत्र ताभिश्च पुरुषाः। श्लोक 41। कृष्णदीक्षां गुरोः प्राप्तैस्तुलसीमालिके गले। कृष्णदीक्षां गुरोः प्राप्तैस्तुलसीमालिके गले। धार्ये नित्यं चोर्ध्वपुण्ड्रं ललाटादौ द्विजातिभिः। धार्ये नित्यं चोर्ध्वपुण्ड्रं ललाटादौ द्विजातिभिः। श्लोक 42। तत्तु गोपीचन्दनेन चन्दनेनाथवा हरेः। तत्तु गोपीचन्दनेन चन्दनेनाथवा हरेः। कार्यं पूजावशिष्टेन केशरादियुतेन च। कार्यं पूजावशिष्टेन केशरादियुतेन च। श्लोक 43। तन्मध्य एव कर्तव्यः पुण्ड्रद्रव्येण चन्द्रक। तन्मध्य एव कर्तव्यः पुण्ड्रद्रव्येण चन्द्रक। कुङ्कुमेनाथवा वृत्तो राधा लक्ष्मी प्रसादिना।
कुङ्कुमेनाथवा वृत्तो राधा लक्ष्मी प्रसादिना। श्लोक 44। सच्छुद्रा कृष्ण भक्ता ये तैस्तु मालोर्ध्व पुण्ड्रके। सच्छुद्रा कृष्ण भक्ता ये तैस्तु मालोर्ध्व पुण्ड्रके। द्विजातिवद्धारणीये निज धर्मेषु संस्थितैः। द्विजातिवद्धारणीये निज धर्मेषु संस्थितैः। श्लोक 45। भक्तैस्तदितरैर्माले चन्दनादिन्धनोद्भवे। भक्तैस्तदितरैर्माले चन्दनादिन्धनोद्भवे। धार्ये कंठे ललाटेथ कार्य केवल चंद्रक। धार्ये कंठे ललाटेथ कार्य केवल चंद्रक। श्लोक 46। त्रिपुंड्र रुद्राक्ष धृतिर येषां स्यात् स्वकुलागता। त्रिपुंड्र रुद्राक्ष धृतिर येषां स्यात् स्वकुलागता। तैस्तु विप्रादिभिः क्वापि न त्याज्या सा मदाश्रितैः। तैस्तु विप्रादिभिः क्वापि न त्याज्या सा मदाश्रितैः। श्लोक 47। ऐकात्म्यमेव विज्ञेयं नारायण महेशयोः। ऐकात्म्यमेव विज्ञेयं नारायण महेशयोः। उभयोर्ब्रह्मरूपेण वेदेषु प्रतिपादनात्। उभयोर्ब्रह्मरूपेण वेदेषु प्रतिपादनात्। श्लोक 48। शास्त्रोक्तापद्धर्मो यः स त्वल्पापदि कर्हिचित्। शास्त्रोक्तापद्धर्मो यः स त्वल्पापदि कर्हिचित्। मदाश्रितैर्मुख्यतया ग्रहीतव्यो न मानवैः। मदाश्रितैर्मुख्यतया ग्रहीतव्यो न मानवैः। श्लोक 49। प्रत्यहं तो प्रबोद्धव्यं पूर्वमेवोदयाद्रवेः। प्रत्यहं तो प्रबोद्धव्यं पूर्वमेवोदयाद्रवेः। विधाय कृष्णस्मरणं कार्यशौचविधिस्ततः। विधाय कृष्णस्मरणं कार्यशौचविधिस्ततः। श्लोक 50। उपविश्येव चैकत्र कर्तव्यं दन्तधावनम्। उपविश्येव चैकत्र कर्तव्यं दन्तधावनम्। स्नात्वा शुच्यम्बुनाधौ ते परिधार्ये च वाससि। स्नात्वा शुच्यम्बुनाधौ ते परिधार्ये च वाससि। श्लोक 51। उपविश्य ततः शुद्ध आसने शुचिभूतले। उपविश्य ततः शुद्ध आसने शुचिभूतले। असंकीर्ण उपस्पृश्यं प्राङ्मुखं वोत्तरामुखम्। असंकीर्ण उपस्पृश्यं प्राङ्मुखं वोत्तरामुखम्। श्लोक 52। कर्तव्यमूर्ध्वपुण्ड्रं च पुंभिरेव सचन्द्रकम्। कर्तव्यमूर्ध्वपुण्ड्रं च पुंभिरेव सचन्द्रकम्। कार्यसधवनारीभिर्भाले कुङ्कुमचन्द्रकः। कार्यसधवनारीभिर्भाले कुङ्कुमचन्द्रकः। श्लोक 53। पुण्ड्रं वा चन्द्रको भाले न कार्यो मृतनाथया। पुण्ड्रं वा चन्द्रको भाले न कार्यो मृतनाथया। मनसा पूजनं कार्यं ततः कृष्णस्य चाखिलैः। मनसा पूजनं कार्यं ततः कृष्णस्य चाखिलैः। श्लोक 54। प्रणम्य राधा कृष्णस्य लेख्यार्चां तत आदरात्। प्रणम्य राधा कृष्णस्य लेख्यार्चां तत आदरात्। शक्त्या जपित्वा तन्मन्त्रं कर्तव्यं व्यावहारिकम्। शक्त्या जपित्वा तन्मन्त्रं कर्तव्यं व्यावहारिकम्। श्लोक 55। ये त्वम्बरीष्वद्भक्ता स्युरिहात्मनिवेदिनः। ये त्वम्बरीष्वद्भक्ता स्युरिहात्मनिवेदिनः। तैश्च मानसपूजान्तं कार्यमुक्तक्रमेण वै। तैश्च मानसपूजान्तं कार्यमुक्तक्रमेण वै। श्लोक 56। शैलिवा धातुजा मूर्ति शालग्रामोर्चयेव तैः। शैलिवा धातुजा मूर्ति शालग्रामोर्चयेव तैः। द्रव्यैर्यथाप्तैः कृष्णस्य जप्योथाष्टाक्षरो मनुः। द्रव्यैर्यथाप्तैः कृष्णस्य जप्योथाष्टाक्षरो मनुः। श्लोक 57। स्तोत्रादेरथ कृष्णस्य पाठकार्य स्वशक्तितः। स्तोत्रादेरथ कृष्णस्य
पाठकार्य स्वशक्तितः तथा नधीत गीर्वाणैः कार्यं तन्नाम कीर्तनम् तथा नधीत गीर्वाणैः कार्यं तन्नाम कीर्तनम्। श्लोक 58। हरेर्विधाय नैवेद्यं भोज्यं प्रासादिकं ततः हरेर्विधाय नैवेद्यं भोज्यं प्रासादिकं ततः कृष्णसेवा परैप्रीत्या भवितव्यं च तैः सदा कृष्णसेवा परैप्रीत्या भवितव्यं च तैः सदा। श्लोक 59। प्रोक्तास्ते निर्गुणा भक्ता निर्गुणस्य हरेर्यतः प्रोक्तास्ते निर्गुणा भक्ता निर्गुणस्य हरेर्यतः सम्बन्धात् तत्क्रियाः सर्वा भवन्त्येव हि निर्गुणाः सम्बन्धात् तत्क्रियाः सर्वा भवन्त्येव हि निर्गुणाः। श्लोक 60। भक्तैरेतैस्तु कृष्णाया नर्पितं वार्यपि क्वचित् भक्तैरेतैस्तु कृष्णाया नर्पितं वार्यपि क्वचित् न पेयं नैव भक्षं च पत्रकन्दफलाद्यपि न पेयं नैव भक्षं च पत्रकन्दफलाद्यपि। श्लोक 61। सर्वैरशक्तौ वार्धक्यात् गरीयस्यापदाथवा सर्वैरशक्तौ वार्धक्यात् गरीयस्यापदाथवा भक्ताय कृष्णमन्यस्मै दत्त्वा वृत्यं यथा बलम् भक्ताय कृष्णमन्यस्मै दत्त्वा वृत्यं यथा बलम्। श्लोक 62। आचार्येणैव दत्तं यत् यच्च तेन प्रतिष्ठितम् आचार्येणैव दत्तं यत् यच्च तेन प्रतिष्ठितम् कृष्णस्वरूपं तत्सेव्यं वन्द्यमेवेतरत्तु यत् कृष्णस्वरूपं तत्सेव्यं वन्द्यमेवेतरत्तु यत्। श्लोक 63। भगवन्मन्दिरं सर्वैः सायं गन्तव्यमन्वहम् भगवन्मन्दिरं सर्वैः सायं गन्तव्यमन्वहम् नाम संकीर्तनं कार्यं तत्रोच्चैराधिकापतेः नाम संकीर्तनं कार्यं तत्रोच्चैराधिकापतेः। श्लोक 64। कार्यास्तस्य कथावार्ता श्रव्याश्च परमादरात् कार्यास्तस्य कथावार्ता श्रव्याश्च परमादरात् वादित्रसहितं कार्यं कृष्णकीर्तनमुत्सवे वादित्रसहितं कार्यं कृष्णकीर्तनमुत्सवे। श्लोक 65। प्रत्यहं कार्यमित्थं हि सर्वैरपि मदाश्रितैः प्रत्यहं कार्यमित्थं हि सर्वैरपि मदाश्रितैः संस्कृतप्राकृतग्रन्थाभ्यासश्चापि यथामति संस्कृतप्राकृतग्रन्थाभ्यासश्चापि यथामति। श्लोक 66। यादृशैर्यो गुणैर्युक्तस्तादृशे स तु कर्मणि यादृशैर्यो गुणैर्युक्तस्तादृशे स तु कर्मणि योजनीयो विचार्यैव नान्यथा तु कदाचन योजनीयो विचार्यैव नान्यथा तु कदाचन। श्लोक 67। अन्नवस्त्रादिभिः सर्वे स्वकीया परिचारकाः अन्नवस्त्रादिभिः सर्वे स्वकीया परिचारकाः संभावनीयाः सततं यथा योग्यं यथा धनं संभावनीयाः सततं यथा योग्यं यथा धनं। श्लोक 68। यादृग्गुणो यः पुरुषः तादृशा वचनेन स यादृग्गुणो यः पुरुषः तादृशा वचनेन स देशकालानुसारेण भाषणीयो न चान्यथा देशकालानुसारेण भाषणीयो न चान्यथा। श्लोक 69। गुरुभूपाल वशिष्ठ त्यागी विद्वत् तपस्विनाम् गुरुभूपाल वशिष्ठ त्यागी विद्वत् तपस्विनाम् अभ्युत्थानादिना कार्य सन्मानो विनयान्वितैः अभ्युत्थानादिना कार्य सन्मानो विनयान्वितैः। श्लोक 70। नोरौ कृत्वा पादमेकं गुरुदेव नृपान्तिके नोरौ कृत्वा पादमेकं गुरुदेव नृपान्तिके उपवेश्यं सभायां च जानुबद्ध्वा न वाससा उपवेश्यं सभायां च जानुबद्ध्वा न वाससा। श्लोक 71। विवादो नैव कर्तव्यः स्वाचार्येण सह क्वचित् विवादो नैव कर्तव्यः स्वाचार्येण सह क्वचित् पूज्योन्नधनवस्त्राद्यैर्यथाशक्ति स चाखिलैः पूज्योन्नधनवस्त्राद्यैर्यथाशक्ति स चाखिलैः। श्लोक 72।
तमायान्तं निशम्याशु प्रत्युद्गन्तव्यमादरात् तमायान्तं निशम्याशु प्रत्युद्गन्तव्यमादरात् तस्मिन् यात्यनुगम्यं च ग्रामान्तावधिमत्श्रितैः तस्मिन् यात्यनुगम्यं च ग्रामान्तावधिमत्श्रितैः। श्लोक 73। अपि भूरि फलं कर्म धर्मापेतं भवेद्यदि अपि भूरि फलं कर्म धर्मापेतं भवेद्यदि आचर्यं तर्हि तन्नैव धर्म सर्वार्थदोस्तिः आचर्यं तर्हि तन्नैव धर्म सर्वार्थदोस्तिः। श्लोक 74। पूर्वैर्महद्भिरपि यद् अधर्माचरणं क्वचित् पूर्वैर्महद्भिरपि यद् अधर्माचरणं क्वचित् कृतं स्यात् तत्तु न ग्राह्यं ग्राह्यो धर्मस्तु तत्कृतः कृतं स्यात् तत्तु न ग्राह्यं ग्राह्यो धर्मस्तु तत्कृतः। श्लोक 75। गुह्यवार्ता तु कस्यापि प्रकाश्या नैव कुत्रचित् गुह्यवार्ता तु कस्यापि प्रकाश्या नैव कुत्रचित् समदृष्ट्या न कार्यश्च यथार्हार्चा व्यतिक्रमः समदृष्ट्या न कार्यश्च यथार्हार्चा व्यतिक्रमः। श्लोक 76। विशेषनियमोधार्यश्चातुर्मास्येऽखिलैरपि विशेषनियमोधार्यश्चातुर्मास्येऽखिलैरपि एकस्मिन् श्रावणे मासि स त्वशक्तैस्तु मानवैः एकस्मिन् श्रावणे मासि स त्वशक्तैस्तु मानवैः। श्लोक 77। विष्णो कथाया श्रवणं वाचनं गुणकीर्तनं विष्णो कथाया श्रवणं वाचनं गुणकीर्तनं महापूजा मंत्रजपः स्तोत्रपाठ प्रदक्षिणाः महापूजा मंत्रजपः स्तोत्रपाठ प्रदक्षिणाः। श्लोक 78। साष्टांग प्रणतिश्चेति नियमा उत्तमा मताः साष्टांग प्रणतिश्चेति नियमा उत्तमा मताः एतेष्वेकतमो भक्त्या धारणीयो विशेषतः एतेष्वेकतमो भक्त्या धारणीयो विशेषतः। श्लोक 79। एकादशीनां सर्वासां कर्तव्यं व्रतमादरात् एकादशीनां सर्वासां कर्तव्यं व्रतमादरात् कृष्णजन्मदिनानां च शिवरात्रेश्च सोत्सवम् कृष्णजन्मदिनानां च शिवरात्रेश्च सोत्सवम्। श्लोक 80। उपवास दिने त्याज्या दिवा निद्रा प्रयत्नतः उपवास दिने त्याज्या दिवा निद्रा प्रयत्नतः उपवासस्तया नश्येन्मैथुनेनेव यनृणाम् उपवासस्तया नश्येन्मैथुनेनेव यनृणाम्। श्लोक 81। सर्ववैष्णवराजश्री वल्लभाचार्य नंदन सर्ववैष्णवराजश्री वल्लभाचार्य नंदन श्रीविठ्ठलेशः कृतवान् यं व्रतोत्सवनिर्णयम् श्रीविठ्ठलेशः कृतवान् यं व्रतोत्सवनिर्णयम्। श्लोक 82। कार्यास्तमनुसृत्यैव सर्व एव व्रतोत्सवाः कार्यास्तमनुसृत्यैव सर्व एव व्रतोत्सवाः सेवारीतिश्च कृष्णस्य ग्राह्या तदुदितैव हि सेवारीतिश्च कृष्णस्य ग्राह्या तदुदितैव हि। श्लोक 83। कर्तव्या द्वारिका मुख्य तीर्थयात्रा यथा विधि कर्तव्या द्वारिका मुख्य तीर्थयात्रा यथा विधि सर्वैरपि यथाशक्ति भाव्यं दीनेषु वत्सलैः सर्वैरपि यथाशक्ति भाव्यं दीनेषु वत्सलैः। श्लोक 84। विष्णु शिवो गणपति पार्वती च दिवाकरः विष्णु शिवो गणपति पार्वती च दिवाकरः एता पूज्यतया मान्या देवता पंचमामकैः एता पूज्यतया मान्या देवता पंचमामकैः। श्लोक 85। भूताद्युपद्रवे क्वापि वर्म नारायणात्मकम् भूताद्युपद्रवे क्वापि वर्म नारायणात्मकम् जप्यं च हनुमन्मन्त्रो जप्यो न क्षुद्रदैवतः जप्यं च हनुमन्मन्त्रो जप्यो न क्षुद्रदैवतः। श्लोक 86। रवेरिन्दोश्चोपरागे जायमाने पराक्रियाः
रवेरिन्दोश्चोपरागे जायमाने पराक्रियाः हित्वाशु शुचिभिः सर्वैः कार्यकृष्णमनोर्जपः हित्वाशु शुचिभिः सर्वैः कार्यकृष्णमनोर्जपः। श्लोक 87। जातायामथ तन्मुक्तो कृत्वा स्नानं सचेलकम् जातायामथ तन्मुक्तो कृत्वा स्नानं सचेलकम् देयं दानं गृही जनैः शक्त्यान्यस्त्वर्च ईश्वरः देयं दानं गृही जनैः शक्त्यान्यस्त्वर्च ईश्वरः। श्लोक 88। जन्माशोचं मृताशोचं स्वसंबंधानुसारतः जन्माशोचं मृताशोचं स्वसंबंधानुसारतः पालनीयं यथाशास्त्रं चातुर्वर्ण्यजनैर्मम पालनीयं यथाशास्त्रं चातुर्वर्ण्यजनैर्मम। श्लोक 89। भाव्यं शमदमक्षान्ते सन्तोषादिगुणान्वितैः भाव्यं शमदमक्षान्ते सन्तोषादिगुणान्वितैः ब्राह्मणैः शौर्यधैर्यादि गुणोपेतैश्च बाहुजैः ब्राह्मणैः शौर्यधैर्यादि गुणोपेतैश्च बाहुजैः। श्लोक 90। वैश्यैश्च कृषिवाणिज्य कुसीदमुखवृत्तिभिः वैश्यैश्च कृषिवाणिज्य कुसीदमुखवृत्तिभिः भवितव्यं तथा शूद्रैर्द्विजसेवादिवृत्तिभिः भवितव्यं तथा शूद्रैर्द्विजसेवादिवृत्तिभिः। श्लोक 91। संस्काराश्चान्निकं साद्धं यथा कालं यथा धनं संस्काराश्चान्निकं साद्धं यथा कालं यथा धनं स्वस्वगृह्यानुसारेण कर्तव्यं च द्विजन्मभिः स्वस्वगृह्यानुसारेण कर्तव्यं च द्विजन्मभिः। श्लोक 92। अज्ञानात् ज्ञानतो वापि गुरु वा लघुपातकम् अज्ञानात् ज्ञानतो वापि गुरु वा लघुपातकम् क्वापि स्यात् तर्हि तत्प्रायश्चित्तं कार्यं स्वशक्तितः क्वापि स्यात् तर्हि तत्प्रायश्चित्तं कार्यं स्वशक्तितः। श्लोक 93। वेदाश्च व्याससूत्राणि श्रीमद्भागवताभिधम् वेदाश्च व्याससूत्राणि श्रीमद्भागवताभिधम् पुराणं भारते तु श्रीविष्णोर्नाम सहस्रकम् पुराणं भारते तु श्रीविष्णोर्नाम सहस्रकम्। श्लोक 94। तथा श्रीभगवद्गीता नीतिश्च विदुरोदिता तथा श्रीभगवद्गीता नीतिश्च विदुरोदिता श्रीवासुदेव माहात्म्यं स्कान्दवैष्णवखण्डगम् श्रीवासुदेव माहात्म्यं स्कान्दवैष्णवखण्डगम्। श्लोक 95। धर्मशास्त्रान्तर्गता च याज्ञवल्क्य स्मृतिः धर्मशास्त्रान्तर्गता च याज्ञवल्क्य स्मृतिः एतान्यष्टममिष्टानि सत्शास्त्राणि भवन्ति एतान्यष्टममिष्टानि सत्शास्त्राणि भवन्ति। श्लोक 96। स्वहितेच्छुभिरेतानि मच्शिष्यैः सकलैरपि स्वहितेच्छुभिरेतानि मच्शिष्यैः सकलैरपि श्रोतव्यान्यथ पाठ्यानि कथनीयानि च द्विजैः श्रोतव्यान्यथ पाठ्यानि कथनीयानि च द्विजैः। श्लोक 97। तत्राचार व्यवहृति निष्कृतानां च निर्णये तत्राचार व्यवहृति निष्कृतानां च निर्णये ग्राह्यामिताक्षरोपेता याज्ञवल्क्यस्य तु स्मृतिः ग्राह्यामिताक्षरोपेता याज्ञवल्क्यस्य तु स्मृतिः। श्लोक 98। श्रीमद्भागवतस्येषु स्कन्धौ दशमपञ्चमौ श्रीमद्भागवतस्येषु स्कन्धौ दशमपञ्चमौ सर्वाधिकतया ज्ञेयो कृष्णमाहात्म्यबुद्धये सर्वाधिकतया ज्ञेयो कृष्णमाहात्म्यबुद्धये। श्लोक 99। दशमः पंचमः स्कन्धो याज्ञवल्क्यस्य च स्मृतिः दशमः पंचमः स्कन्धो याज्ञवल्क्यस्य च स्मृतिः भक्तिशास्त्रं योगशास्त्रं धर्मशास्त्रं क्रमेण मे भक्तिशास्त्रं योगशास्त्रं धर्मशास्त्रं क्रमेण मे। श्लोक 100।
शारीरकाणां भगवद्गीतायाश्चावगम्यताम् शारीरकाणां भगवद्गीतायाश्चावगम्यताम् रामानुजाचार्यकृतं भाष्यमाध्यात्मिकं मम रामानुजाचार्यकृतं भाष्यमाध्यात्मिकं मम। श्लोक 101। एतेषु यानि वाक्यानि श्रीकृष्णस्य वृषस्य च एतेषु यानि वाक्यानि श्रीकृष्णस्य वृषस्य च अत्युत्कर्षपराणि स्युः तथा भक्तिविरागयोः अत्युत्कर्षपराणि स्युः तथा भक्तिविरागयोः। श्लोक 102। मंतव्यानि प्रधानानि तान्येवेतरवाक्यतः मंतव्यानि प्रधानानि तान्येवेतरवाक्यतः धर्मेण सहिता कृष्ण भक्तिः कार्येति तद्रहः धर्मेण सहिता कृष्ण भक्तिः कार्येति तद्रहः। श्लोक 103। धर्मो ज्ञेयः सदाचार श्रुतिस्मृत्युपपादितः धर्मो ज्ञेयः सदाचार श्रुतिस्मृत्युपपादितः माहात्म्यज्ञानयुग्भूरि स्नेहो भक्तिश्च माधवे माहात्म्यज्ञानयुग्भूरि स्नेहो भक्तिश्च माधवे। श्लोक 104। वैराग्यं ज्ञेयमप्रीति श्रीकृष्णेतरवस्तुषु वैराग्यं ज्ञेयमप्रीति श्रीकृष्णेतरवस्तुषु ज्ञानं च जीवमायेष रूपाणां सुष्ठुवेदनम् ज्ञानं च जीवमायेष रूपाणां सुष्ठुवेदनम्। श्लोक 105। हृत्स्थोणुसूक्ष्मश्चिद्रूपो ज्ञाता व्याप्याखिलां तनुम् हृत्स्थोणुसूक्ष्मश्चिद्रूपो ज्ञाता व्याप्याखिलां तनुम् ज्ञानशक्त्या स्थितो जीवो ज्ञेयोच्छेद्यादिलक्षणः ज्ञानशक्त्या स्थितो जीवो ज्ञेयोच्छेद्यादिलक्षणः। श्लोक 106। त्रिगुणात्मा तमः कृष्ण शक्तिर्देह तदीययोः त्रिगुणात्मा तमः कृष्ण शक्तिर्देह तदीययोः जीवस्य चाहं ममता हेतुर्मायावगम्यताम् जीवस्य चाहं ममता हेतुर्मायावगम्यताम्। श्लोक 107। हृदये जिह्वज्जीवे योऽन्तर्यामी तया स्थितः हृदये जिह्वज्जीवे योऽन्तर्यामी तया स्थितः ज्ञेयस्वतन्त्र ईशोऽसौ सर्वकर्मफलप्रदः ज्ञेयस्वतन्त्र ईशोऽसौ सर्वकर्मफलप्रदः। श्लोक 108। स श्रीकृष्णः परं ब्रह्म भगवान् पुरुषोत्तमः स श्रीकृष्णः परं ब्रह्म भगवान् पुरुषोत्तमः उपास्य इष्टदेवो नः सर्वाविर्भावकारणम् उपास्य इष्टदेवो नः सर्वाविर्भावकारणम्। श्लोक 109। स राधया युतो ज्ञेयो राधाकृष्ण इति प्रभुः स राधया युतो ज्ञेयो राधाकृष्ण इति प्रभुः रुक्मिण्या रमयोपेतो लक्ष्मीनारायणः सहि रुक्मिण्या रमयोपेतो लक्ष्मीनारायणः सहि। श्लोक 110। ज्ञेयोऽर्जुनेन युक्तोऽसौ नरनारायणाभिधः ज्ञेयोऽर्जुनेन युक्तोऽसौ नरनारायणाभिधः बलभद्रादियोगेन तत्तन्नामोच्यते स च बलभद्रादियोगेन तत्तन्नामोच्यते स च। श्लोक 111। एते राधादयो भक्तास्तस्य स्युः पार्श्वतः क्वचित् एते राधादयो भक्तास्तस्य स्युः पार्श्वतः क्वचित् क्वचित् तदङ्गेति स्नेहात् स तु ज्ञेयस्तदैकलः क्वचित् तदङ्गेति स्नेहात् स तु ज्ञेयस्तदैकलः। श्लोक 112। अतश्चास्य स्वरूपेषु भेदो ज्ञेयो न सर्वथा अतश्चास्य स्वरूपेषु भेदो ज्ञेयो न सर्वथा चतुरादिभुजत्वं तु द्विबाहोस्तस्य चैच्छिकम् चतुरादिभुजत्वं तु द्विबाहोस्तस्य चैच्छिकम्। श्लोक 113। तस्यैव सर्वथा भक्ति कर्तव्या मनुजैर्भुवि
तस्यैव सर्वथा भक्ति कर्तव्या मनुजैर्भुवि निःश्रेयसकरं किञ्चित् ततोऽन्यन्येति दृश्यताम् निःश्रेयसकरं किञ्चित् ततोऽन्यन्येति दृश्यताम्। श्लोक 114। गुणिनां गुणवत्ताया ज्ञेयं ह्येतत्परं फलम् गुणिनां गुणवत्ताया ज्ञेयं ह्येतत्परं फलम् कृष्णे भक्तिश्च सत्संगो न्यथा यान्ति विदोऽप्यधः कृष्णे भक्तिश्च सत्संगो न्यथा यान्ति विदोऽप्यधः। श्लोक 115। कृष्णस्तदवताराश्च ध्येयास्तत्प्रतिमापि च कृष्णस्तदवताराश्च ध्येयास्तत्प्रतिमापि च न तु जीवानुदेवाद्या भक्ता ब्रह्मविदोऽपि च न तु जीवानुदेवाद्या भक्ता ब्रह्मविदोऽपि च। श्लोक 116। निजात्मानं ब्रह्मरूपं देहत्रयविलक्षणं निजात्मानं ब्रह्मरूपं देहत्रयविलक्षणं विभाव्यतेन कर्तव्या भक्ति कृष्णस्य सर्वदा विभाव्यतेन कर्तव्या भक्ति कृष्णस्य सर्वदा। श्लोक 117। श्रव्य श्रीमद्भागवत दशम स्कंद आदरात् श्रव्य श्रीमद्भागवत दशम स्कंद आदरात् प्रत्यहं वा सकृद्वर्षे वर्षे वाच्योऽथ पंडितैः प्रत्यहं वा सकृद्वर्षे वर्षे वाच्योऽथ पंडितैः। श्लोक 118। कारणीया पुरश्चर्या पुण्यस्थानेस्य शक्तितः कारणीया पुरश्चर्या पुण्यस्थानेस्य शक्तितः विष्णुनाम सहस्रादेश्चापि कार्येप्सितप्रदा विष्णुनाम सहस्रादेश्चापि कार्येप्सितप्रदा। श्लोक 119। दैव्यामापदि कष्टायां मानुष्यां वा गदादिषु दैव्यामापदि कष्टायां मानुष्यां वा गदादिषु यथा स्वपररक्षा स्यात् तथा वृत्त्यं न चान्यथा यथा स्वपररक्षा स्यात् तथा वृत्त्यं न चान्यथा। श्लोक 120। देशकाल वयोवित्त जाति शक्त्यनुसारतः देशकाल वयोवित्त जाति शक्त्यनुसारतः आचारो व्यवहारश्च निष्कृतं चावधार्यताम् आचारो व्यवहारश्च निष्कृतं चावधार्यताम्। श्लोक 121। मतं विशिष्टाद्वैतं मे गोलोकोधाम चेप्सितं मतं विशिष्टाद्वैतं मे गोलोकोधाम चेप्सितं तत्र ब्रह्मात्मना कृष्ण सेवा मुक्तिश्च गम्यताम् तत्र ब्रह्मात्मना कृष्ण सेवा मुक्तिश्च गम्यताम्। श्लोक 122। एते साधारणा धर्मा पुंसां स्त्रीणां च सर्वतः एते साधारणा धर्मा पुंसां स्त्रीणां च सर्वतः मदाश्रितानां कथिता विशेषा नथ कीर्तये मदाश्रितानां कथिता विशेषा नथ कीर्तये। श्लोक 123। मज्ज्येष्ठावरजभ्रातृसुताभ्यां तु कदाचन मज्ज्येष्ठावरजभ्रातृसुताभ्यां तु कदाचन स्वासन्न सम्बन्धहीना नोपदेश्या हि योषितः स्वासन्न सम्बन्धहीना नोपदेश्या हि योषितः। श्लोक 124। न स्पृष्टव्याश्च ताः क्वापि भाषणीयाश्च ता नहि न स्पृष्टव्याश्च ताः क्वापि भाषणीयाश्च ता नहि क्रौर्यं कार्यं न कस्मिंश्चिन्न्यासो रक्षो न कस्यचित् क्रौर्यं कार्यं न कस्मिंश्चिन्न्यासो रक्षो न कस्यचित्। श्लोक 125। प्रतिभूत्वं न कस्यापि कार्यं च व्यावहारिके प्रतिभूत्वं न कस्यापि कार्यं च व्यावहारिके भिक्षया पदतिक्रम्या न तु कार्यमृणं क्वचित् भिक्षया पदतिक्रम्या न तु कार्यमृणं क्वचित्। श्लोक 126। स्वशिष्यार्पितधान्यस्य कर्तव्यो विक्रयो न च स्वशिष्यार्पितधान्यस्य कर्तव्यो विक्रयो न च जीर्णं दत्त्वा नवीनं तु ग्राह्यं तन्नैष विक्रयः जीर्णं दत्त्वा नवीनं तु ग्राह्यं तन्नैष विक्रयः। श्लोक 127। भाद्रशुक्लचतुर्थ्यां च कार्यं विघ्नेशपूजनं
भाद्रशुक्लचतुर्थ्यां च कार्यं विघ्नेशपूजनम् ईशकृष्णचतुर्दश्यां कार्यार्चा च हनुमतः ईशकृष्णचतुर्दश्यां कार्यार्चा च हनुमतः। શ્લોક 128 મદાશ્રિતાનાં સર્વેષાં ધર્મરક્ષણહેતવે મદાશ્રિતાનાં સર્વેષાં ધર્મરક્ષણહેતવે ગુરુત્વે સ્થાપિતાભ્યાં ચ તાભ્યાં દીક્ષામુમુક્ષવઃ ગુરુત્વે સ્થાપિતાભ્યાં ચ તાભ્યાં દીક્ષામુમુક્ષવઃ। શ્લોક 129 યથાધિકારં સંસ્થાપ્યા સ્વે સ્વે ધર્મે નિજાશ્રિતાઃ યથાધિકારં સંસ્થાપ્યા સ્વે સ્વે ધર્મે નિજાશ્રિતાઃ માન્યાઃ સંતશ્ચ કર્તવ્ય સત્શાસ્ત્રાભ્યાસ આદરાત માન્યાઃ સંતશ્ચ કર્તવ્ય સત્શાસ્ત્રાભ્યાસ આદરાત। શ્લોક 130 મયા પ્રતિષ્ઠાપિતાનાં મંદિરેષુ મહત્સુ ચ મયા પ્રતિષ્ઠાપિતાનાં મંદિરેષુ મહત્સુ ચ લક્ષ્મીનારાયણાદીનાં સેવા કાર્યા યથાવિધિ લક્ષ્મીનારાયણાદીનાં સેવા કાર્યા યથાવિધિ। શ્લોક 131 ભગવન મંદિરં પ્રાપ્તો યોન્નાર્થી કોપી માનવ ભગવન મંદિરં પ્રાપ્તો યોન્નાર્થી કોપી માનવ આદરાત સતુ સંભાવ્યો દાને નાન્નસ્ય શક્તિતઃ આદરાત સતુ સંભાવ્યો દાને નાન્નસ્ય શક્તિતઃ। શ્લોક 132 સંસ્થાપ્ય વિપ્રમ વિદ્વાંસં પાઠશાલાં વિધાપ્ય ચ સંસ્થાપ્ય વિપ્રમ વિદ્વાંસં પાઠશાલાં વિધાપ્ય ચ પ્રવર્તનીયા સદ્વિદ્યા ભુવિ યત્સુકૃતં મહત પ્રવર્તનીયા સદ્વિદ્યા ભુવિ યત્સુકૃતં મહત। શ્લોક 133 અથૈતયોસ્તુ ભાર્યાભ્યામ આજ્ઞયા પત્યુરાત્મનઃ અથૈતયોસ્તુ ભાર્યાભ્યામ આજ્ઞયા પત્યુરાત્મનઃ કૃષ્ણમંત્રોપદેશશ્ચ કર્તવ્ય સ્ત્રીભ્ય એવ હિ કૃષ્ણમંત્રોપદેશશ્ચ કર્તવ્ય સ્ત્રીભ્ય એવ હિ। શ્લોક 134 શ્વાસન સંબંધહીના નરાસ્તાભ્યામ તુ કરહિચિત શ્વાસન સંબંધહીના નરાસ્તાભ્યામ તુ કરહિચિત ન સ્પૃષ્ટવ્યા ન ભાષ્યાશ્ચ તેભ્યો દર્શમ મુખમ ન ચ ન સ્પૃષ્ટવ્યા ન ભાષ્યાશ્ચ તેભ્યો દર્શમ મુખમ ન ચ। શ્લોક 135 ગૃહાખ્યાશ્રમિણો યે સ્યુઃ પુરુષા મદુપાશ્રિતાઃ ગૃહાખ્યાશ્રમિણો યે સ્યુઃ પુરુષા મદુપાશ્રિતાઃ શ્વાસન સંબંધહીના ન સ્પૃશ્યા વિધવાશ્ચ તૈઃ શ્વાસન સંબંધહીના ન સ્પૃશ્યા વિધવાશ્ચ તૈઃ। શ્લોક 136 માત્રા સ્વસ્રા દુહિત્રા વા વિજને તુ વયસ્થયા માત્રા સ્વસ્રા દુહિત્રા વા વિજને તુ વયસ્થયા અનાપદી ન તૈસ્થેયં કાર્યં દાનં ન યોષિતઃ અનાપદી ન તૈસ્થેયં કાર્યં દાનં ન યોષિતઃ। શ્લોક 137 પ્રસંગો વ્યવહારેણ યસ્યા કેનાપી ભૂપતેઃ પ્રસંગો વ્યવહારેણ યસ્યા કેનાપી ભૂપતેઃ ભવેત્તસ્યા સ્ત્રિયા કાર્ય પ્રસંગો નૈવ સર્વથા ભવેત્તસ્યા સ્ત્રિયા કાર્ય પ્રસંગો નૈવ સર્વથા। શ્લોક 138 અન્નાદ્યય શક્તિતોભ્યર્ચ્યો યતિથિસ્તૈર્ગૃહાગતઃ અન્નાદ્યય શક્તિતોભ્યર્ચ્યો યતિથિસ્તૈર્ગૃહાગતઃ દૈવં પિત્ર્યં યથાશક્તિ કર્તવ્યં ચ યથોચિતં દૈવં પિત્ર્યં યથાશક્તિ કર્તવ્યં ચ યથોચિતં। શ્લોક 139 યાવज्जीवं ચ શુશ્રૂષા કાર્યા માતુઃ પિતુર્ગુરોઃ યાવज्जीवं ચ શુશ્રૂષા કાર્યા માતુઃ પિતુર્ગુરોઃ રોગાર્તસ્ય મનુષ્યસ્ય યથાશક્તિ ચ મામકૈઃ રોગાર્તસ્ય મનુષ્યસ્ય યથાશક્તિ ચ મામકૈઃ। શ્લોક 140 યથાશક્ત્યુદ્યમઃ કાર્યો નિજવર્ણાશ્રમોચિતઃ યથાશક્ત્યુદ્યમઃ કાર્યો નિજવર્ણાશ્રમોચિતઃ મુષ્કચ્છેદો ન કર્તવ્યો વૃષસ્ય કૃષિવૃત્તિભિઃ
मुष्कच्छेदो न कर्तव्यो वृषस्य कृषिवृत्तिभिः। श्लोक 141 यथाशक्ति यथा कालं संग्रहोन्न धनस्य तैः। यथाशक्ति यथा कालं संग्रहोन्न धनस्य तैः। यावद्व्ययं च कर्तव्यः पशुमद्भिस्तृणस्य च। यावद्व्ययं च कर्तव्यः पशुमद्भिस्तृणस्य च। श्लोक 142 गवादीनां पशूनां च तृणतोयादिभिर्यदि। गवादीनां पशूनां च तृणतोयादिभिर्यदि संभावनं भवेत् स्वेन रक्षास्ते तर्हि नान्यथा। संभावनं भवेत् स्वेन रक्षास्ते तर्हि नान्यथा। श्लोक 143 ससाक्षमन्तरालेखं पुत्रमित्रादिनापि च। ससाक्षमन्तरालेखं पुत्रमित्रादिनापि च भुवित्तदानादानाभ्यां व्यवहार्यं न कर्हिचित्। भुवित्तदानादानाभ्यां व्यवहार्यं न कर्हिचित्। श्लोक 144 कार्ये वैवाहिके स्वस्यान्यस्य वार्प्यधनस्य तु। कार्ये वैवाहिके स्वस्यान्यस्य वार्प्यधनस्य तु भाषाबन्धो न कर्तव्य स साक्ष्यं लेखमन्तरा। भाषाबन्धो न कर्तव्य स साक्ष्यं लेखमन्तरा। श्लोक 145 आयद्रव्यानुसारेण व्ययः कार्यो हि सर्वदा। आयद्रव्यानुसारेण व्ययः कार्यो हि सर्वदा अन्यथा तु महद्दुःखं भवेदित्यवधार्यताम्। अन्यथा तु महद्दुःखं भवेदित्यवधार्यताम्। श्लोक 146 द्रव्यस्यायो भवेद्यावान् व्ययो वा व्यावहारिके। द्रव्यस्यायो भवेद्यावान् व्ययो वा व्यावहारिके तौ संस्मृत्य स्वयं लेख्यो स्वक्षरैः प्रतिवासरम्। तौ संस्मृत्य स्वयं लेख्यो स्वक्षरैः प्रतिवासरम्। श्लोक 147 निजवृत्त्युद्यम प्राप्त धन धान्यादितश्च तैः। निजवृत्त्युद्यम प्राप्त धन धान्यादितश्च तैः अर्प्यो दशांशः कृष्णाय विंशोषस्त्विह दुर्बलैः। अर्प्यो दशांशः कृष्णाय विंशोषस्त्विह दुर्बलैः। श्लोक 148 एकादशी मुखानां च व्रतानां निजशक्तितः। एकादशी मुखानां च व्रतानां निजशक्तितः उद्यापनं यथाशास्त्रं कर्तव्यं चिन्तितार्थदम्। उद्यापनं यथाशास्त्रं कर्तव्यं चिन्तितार्थदम्। श्लोक 149 कर्तव्यं कारणीयं वा श्रावणे मासि सर्वथा। कर्तव्यं कारणीयं वा श्रावणे मासि सर्वथा बिल्वपत्रादिभिः प्रीत्या श्रीमहादेवपूजनम्। बिल्वपत्रादिभिः प्रीत्या श्रीमहादेवपूजनम्। श्लोक 150 स्वाचार्यान्न ऋणं ग्राह्यं श्रीकृष्णस्य च मन्दिरात्। स्वाचार्यान्न ऋणं ग्राह्यं श्रीकृष्णस्य च मन्दिरात् ताभ्यां स्वव्यवहारार्थं पात्रभूषां शुकादि च। ताभ्यां स्वव्यवहारार्थं पात्रभूषां शुकादि च। श्लोक 151 श्रीकृष्ण गुरु साधूनां दर्शनार्थं गतौ पथि। श्रीकृष्ण गुरु साधूनां दर्शनार्थं गतौ पथि तत्स्थानेषु च न ग्राह्यं परान्नं निजपुण्यरुत्। तत्स्थानेषु च न ग्राह्यं परान्नं निजपुण्यरुत्। श्लोक 152 प्रतिज्ञातं धनं देयं यत् स्यात् तत्कर्मकारिणे। प्रतिज्ञातं धनं देयं यत् स्यात् तत्कर्मकारिणे न गोप्यं ऋणशुद्ध्यादि व्यवहार्यं न दुर्जनैः। न गोप्यं ऋणशुद्ध्यादि व्यवहार्यं न दुर्जनैः। श्लोक 153 दुष्कालस्य रिपूणां वा नृपस्योपद्रवेण वा। दुष्कालस्य रिपूणां वा नृपस्योपद्रवेण वा लज्जाधनप्राणनाशः प्राप्तः स्यात् यत्र सर्वथा। लज्जाधनप्राणनाशः प्राप्तः स्यात् यत्र सर्वथा। श्लोक 154 मूलदेशोऽपि सस्वेषां सद्य एव विचक्षणैः। मूलदेशोऽपि सस्वेषां सद्य एव विचक्षणैः त्याज्यो मदाश्रितैस्तेयं
गत्वा देशान्तरं सुखम् त्याज्यो मदाश्रितैस्तेयं गत्वा देशान्तरं सुखम् श्लोक 155 आढ्यैस्तु गृहिभिः कार्या अहिंसा वैष्णवा मखाः आढ्यैस्तु गृहिभिः कार्या अहिंसा वैष्णवा मखाः तीर्थेषु पर्वसु तथा भोज्या विप्राश्च साधवः तीर्थेषु पर्वसु तथा भोज्या विप्राश्च साधवः श्लोक 156 महोत्सवा भगवतः कर्तव्या मन्दिरेषु तैः महोत्सवा भगवतः कर्तव्या मन्दिरेषु तैः देयानि पात्रविप्रेभ्यो दानानि विविधानि च देयानि पात्रविप्रेभ्यो दानानि विविधानि च श्लोक 157 मदाश्रितैर्नृपैर्धर्म शास्त्रमाश्रित्य चाखिलाः मदाश्रितैर्नृपैर्धर्म शास्त्रमाश्रित्य चाखिलाः प्रजा स्वाः पुत्रवत्पाल्या धर्मस्थाप्यो धरातले प्रजा स्वाः पुत्रवत्पाल्या धर्मस्थाप्यो धरातले श्लोक 158 राज्यांगोपाय षड्वर्गा ज्ञेयास्तीर्थानि चाञ्जसा राज्यांगोपाय षड्वर्गा ज्ञेयास्तीर्थानि चाञ्जसा व्यवहारविदः सभ्या दण्ड्या दण्ड्याश्च लक्षणैः व्यवहारविदः सभ्या दण्ड्या दण्ड्याश्च लक्षणैः श्लोक 159 सभर्तृकाभिर्नारीभिः सेव्य स्वपतिरीशवत् सभर्तृकाभिर्नारीभिः सेव्य स्वपतिरीशवत् अंधो रोगी दरिद्रो वा षण्ढो वाच्यं न दुर्वचः अंधो रोगी दरिद्रो वा षण्ढो वाच्यं न दुर्वचः श्लोक 160 रूपयौवनयुक्तस्य गुणिनोऽन्यनरस्य तु रूपयौवनयुक्तस्य गुणिनोऽन्यनरस्य तु प्रसंगो नैव कर्तव्यस्ताभिः साहजिकोऽपि च प्रसंगो नैव कर्तव्यस्ताभिः साहजिकोऽपि च श्लोक 161 नरेक्षनाभ्युरुकूचा नुत्तरीया च नो भवेत् नरेक्षनाभ्युरुकूचा नुत्तरीया च नो भवेत् साध्वी स्त्री न च भण्डेक्षा न निर्लज्जादिसङ्गिनी साध्वी स्त्री न च भण्डेक्षा न निर्लज्जादिसङ्गिनी श्लोक 162 भूषासदं शुकधृति परगेहोपवेशनं भूषासदं शुकधृति परगेहोपवेशनं त्याज्यं हास्यादि च स्त्रीभिः पत्यौ देशान्तरं गते त्याज्यं हास्यादि च स्त्रीभिः पत्यौ देशान्तरं गते श्लोक 163 विधवाभिस्तु योषाभिः सेव्य पतिधिया हरिः विधवाभिस्तु योषाभिः सेव्य पतिधिया हरिः आज्ञायां पितृपुत्रादेर्वृत्यं स्वातन्त्रतो न तु आज्ञायां पितृपुत्रादेर्वृत्यं स्वातन्त्रतो न तु श्लोक 164 स्वासन्नसम्बन्धहीना नरा स्पृश्या न कर्हिचित् स्वासन्नसम्बन्धहीना नरा स्पृश्या न कर्हिचित् तरुणैस्तैश्च तारुण्ये भाष्यं नावश्यकं विना तरुणैस्तैश्च तारुण्ये भाष्यं नावश्यकं विना श्लोक 165 स्तनन्धयस्य नुः स्पर्शे न दोषोऽस्ति पशोरिव स्तनन्धयस्य नुः स्पर्शे न दोषोऽस्ति पशोरिव आवश्यके च वृद्धस्य स्पर्शे तेन च भाषणे आवश्यके च वृद्धस्य स्पर्शे तेन च भाषणे श्लोक 166 विद्यानासन्नसम्बन्धात् ताभिपाठ्या न कापि नु विद्यानासन्नसम्बन्धात् ताभिपाठ्या न कापि नु व्रतोपवासै कर्तव्यो मुहुर्देहदमस्तथा व्रतोपवासै कर्तव्यो मुहुर्देहदमस्तथा श्लोक 167 धनं च धर्मकार्येऽपि स्वनिर्वाहोपयोगि यत् धनं च धर्मकार्येऽपि स्वनिर्वाहोपयोगि यत् देयं ताभिर्न तत्क्वापि देयं चेदधिकं तदा देयं ताभिर्न तत्क्वापि देयं चेदधिकं तदा श्लोक 168 कार्यश्च स्वकृदाहारस्ताभिः स्वापस्तु भूतले कार्यश्च स्वकृदाहारस्ताभिः स्वापस्तु भूतले मैथुनासक्तयोर्वीक्षा क्वापि कार्या न देहिनोः मैथुनासक्तयोर्वीक्षा
ક્વાપી કાર્યા ન દેહિનોઃ. શ્લોક 169. વેશો ન ધાર્યસ્તાભિશ્ચ સુવાસિન્યા સ્ત્રિયાસ્તથા. વેશો ન ધાર્યસ્તાભિશ્ચ સુવાસિન્યા સ્ત્રિયાસ્તથા. ન્યાસિન્યા વિતરાગાયા વિકૃતશ્ચ ન કર્હિચિત. ન્યાસિન્યા વિતરાગાયા વિકૃતશ્ચ ન કર્હિચિત. શ્લોક 170. સંગો ન ગર્ભપાતિન્યા સ્પર્શઃ કાર્યશ્ચ યોષિતઃ. સંગો ન ગર્ભપાતિન્યા સ્પર્શઃ કાર્યશ્ચ યોષિતઃ. શૃંગારવાર્તા ન નૃણાં કાર્યાશ્રવ્યા ન વૈ ક્વચિત. શૃંગારવાર્તા ન નૃણાં કાર્યાશ્રવ્યા ન વૈ ક્વચિત. શ્લોક 171. નિજ સંબંધીભીરપી તારુણ્યે તરુણૈ નરૈઃ. નિજ સંબંધીભીરપી તારુણ્યે તરુણૈ નરૈઃ. સાકં રહસી ન સ્થેયં તાભીરાપદમંતરા. સાકં રહસી ન સ્થેયં તાભીરાપદમંતરા. શ્લોક 172. ન હોલાખેલનં કાર્યં ન ભૂષાદેશ્ચ ધારણં. ન હોલાખેલનં કાર્યં ન ભૂષાદેશ્ચ ધારણં. ન ધાતુસૂત્રયુક્સૂક્ષ્મ વસ્ત્રાદેરપી કર્હિચિત. ન ધાતુસૂત્રયુક્સૂક્ષ્મ વસ્ત્રાદેરપી કર્હિચિત. શ્લોક 173. સધવા વિધવાભિશ્ચ ન સ્નાતવ્યમ નિરંબરમ. સધવા વિધવાભિશ્ચ ન સ્નાતવ્યમ નિરંબરમ. સ્વરજો દર્શનમ સ્ત્રીભીર ગોપનીયમ ન સર્વથા. સ્વરજો દર્શનમ સ્ત્રીભીર ગોપનીયમ ન સર્વથા. શ્લોક 174. મનુષ્યમ ચાંશુકાદીની નારી ક્વાપી રજસ્વલા. મનુષ્યમ ચાંશુકાદીની નારી ક્વાપી રજસ્વલા. દિનત્રયં સ્પૃશેન્નૈવ સ્નાત્વા તુર્યેન્નિસા સ્પૃશેત. દિનત્રયં સ્પૃશેન્નૈવ સ્નાત્વા તુર્યેન્નિસા સ્પૃશેત. શ્લોક 175. નૈષ્ટિકવ્રતવંતો યે વર્ણિનો મદુપાશ્રયાઃ. નૈષ્ટિકવ્રતવંતો યે વર્ણિનો મદુપાશ્રયાઃ. તૈસ્પૃશ્યા ન સ્ત્રિયો ભાષ્યા ન ચ વિક્ષાશ્ચ તા ધિયા. તૈસ્પૃશ્યા ન સ્ત્રિયો ભાષ્યા ન ચ વિક્ષાશ્ચ તા ધિયા. શ્લોક 176. તાસાં વાર્તા ન કર્તવ્યા ન શ્રવ્યાશ્ચ કદાચન. તાસાં વાર્તા ન કર્તવ્યા ન શ્રવ્યાશ્ચ કદાચન. તત્પાદચાર સ્થાનેષુ ન ચ સ્નાનાદિકા ક્રિયાઃ. તત્પાદચાર સ્થાનેષુ ન ચ સ્નાનાદિકા ક્રિયાઃ. શ્લોક 177. દેવતા પ્રતિમાં હિત્વા લેખ્યા કાષ્ટાદિજાપિવા. દેવતા પ્રતિમાં હિત્વા લેખ્યા કાષ્ટાદિજાપિવા. ન યોષિત પ્રતિમા સ્પૃશ્યા ન વિક્ષા બુદ્ધિપૂર્વકમ. ન યોષિત પ્રતિમા સ્પૃશ્યા ન વિક્ષા બુદ્ધિપૂર્વકમ. શ્લોક 178. ન સ્ત્રી પ્રતિકૃતિ કાર્યા ન સ્પૃશ્યમ યોષિતોંશુકમ. ન સ્ત્રી પ્રતિકૃતિ કાર્યા ન સ્પૃશ્યમ યોષિતોંશુકમ. ન વિક્ષમ મૈથુન પરમ પ્રાણીમાત્રમ ચ તૈર્ધિયા. ન વિક્ષમ મૈથુન પરમ પ્રાણીમાત્રમ ચ તૈર્ધિયા. શ્લોક 179. ન સ્પૃશ્યો નેક્ષણીયશ્ચ નારી વેશધર પુમાન. ન સ્પૃશ્યો નેક્ષણીયશ્ચ નારી વેશધર પુમાન. ન કાર્યં સ્ત્રી સમુદ્દિશ્ય ભગવદ્ગુણકીર્તનમ. ન કાર્યં સ્ત્રી સમુદ્દિશ્ય ભગવદ્ગુણકીર્તનમ. શ્લોક 180. બ્રહ્મચર્ય વ્રત ત્યાગ પરમ વાક્યમ ગુરોરપી. બ્રહ્મચર્ય વ્રત ત્યાગ પરમ વાક્યમ ગુરોરપી. તૈર્નમાન્યમ સદા સ્થેયમ ધીરૈસ્તુષ્ટૈર્માનિભિઃ. તૈર્નમાન્યમ સદા સ્થેયમ ધીરૈસ્તુષ્ટૈર્માનિભિઃ. શ્લોક 181. સ્વાતિનૈકટ્યમાયાન્તિ પ્રસભમ વનિતા તુયા. સ્વાતિનૈકટ્યમાયાન્તિ પ્રસભમ વનિતા તુયા. નિવારણીયા સાભાસ્ય તિરસ્કૃત્યાપી વા ધૃતમ. નિવારણીયા સાભાસ્ય તિરસ્કૃત્યાપી વા ધૃતમ. શ્લોક 182. પ્રાણાપદ્યુપપન્નાયાં સ્ત્રીણાં સ્વેષાં ચ વા ક્વચિત. પ્રાણાપદ્યુપપન્નાયાં સ્ત્રીણાં સ્વેષાં ચ વા ક્વચિત. તદા સ્પૃષ્ટ્વાપી તદ્રક્ષા કાર્યા સંભાસ્યતાશ્ચ વા. તદા સ્પૃષ્ટ્વાપી તદ્રક્ષા કાર્યા સંભાસ્યતાશ્ચ વા. શ્લોક 183. તૈલાભ્યંગો ન કર્તવ્યો ન ધાર્યં ચાયુધં તથા. તૈલાભ્યંગો ન કર્તવ્યો ન ધાર્યં ચાયુધં તથા.
वेषो न विकृतो धार्यो जेतव्या रसना च तैः वेषो न विकृतो धार्यो जेतव्या रसना च तैः श्लोक 184 परिवेषण कर्त्री स्यात् यत्र स्त्री विप्रवेशमनि परिवेषण कर्त्री स्यात् यत्र स्त्री विप्रवेशमनि न गम्यं तत्र भिक्षार्थं गन्तव्यमितरत्र तु न गम्यं तत्र भिक्षार्थं गन्तव्यमितरत्र तु श्लोक 185 अभ्यासो वेदशास्त्राणां कार्यश्च गुरुसेवनम् अभ्यासो वेदशास्त्राणां कार्यश्च गुरुसेवनं वर्ज्य स्त्रीणामि वस्त्रेण पुंसां सङ्गश्च तैः सदा वर्ज्य स्त्रीणामि वस्त्रेण पुंसां सङ्गश्च तैः सदा श्लोक 186 चर्मवारी न वैपेयं जात्या विप्रेण केनचित् चर्मवारी न वैपेयं जात्या विप्रेण केनचित् पलाण्डुलशुनाद्यं च तेन भक्षं न सर्वथा पलाण्डुलशुनाद्यं च तेन भक्षं न सर्वथा श्लोक 187 स्नानं सन्ध्यां च गायत्री जपं श्रीविष्णुपूजनं स्नानं सन्ध्यां च गायत्री जपं श्रीविष्णुपूजनम् अकृत्वा वैश्वदेवं च कर्तव्यं नैव भोजनम् अकृत्वा वैश्वदेवं च कर्तव्यं नैव भोजनम् श्लोक 188 साधवो येथ तैः सर्वैर्नैष्ठिकब्रह्मचारिवत् साधवो येथ तैः सर्वैर्नैष्ठिकब्रह्मचारिवत् स्त्रीस्त्रैण सङ्गादिवर्ज्यं जेतव्याश्चान्तरारयः स्त्रीस्त्रैण सङ्गादिवर्ज्यं जेतव्याश्चान्तरारयः श्लोक 189 सर्वेन्द्रियाणि जेयानि रसनातु विशेषतः सर्वेन्द्रियाणि जेयानि रसनातु विशेषतः न द्रव्यसङ्ग्रहः कार्यः कारणीयो न केनचित् न द्रव्यसङ्ग्रहः कार्यः कारणीयो न केनचित् श्लोक 190 न्यासो रक्षो न कस्यापि धैर्यं त्याज्यं न कर्हिचित् न्यासो रक्षो न कस्यापि धैर्यं त्याज्यं न कर्हिचित् न प्रवेशयितव्या च स्वावासे स्त्री कदाचन न प्रवेशयितव्या च स्वावासे स्त्री कदाचन